एकाङ्गधीशं चिदं स्वरूपं शरणैकनाथं श्रीनीलगोत्राधिपति वरेण्य सुरेन्द्रवन्यं प्रणतोऽस्मि नित्यं। शङ्खचक्रं सकिरीटकुण्डलम् सपीतवस्त्रं शरसीरुभक्षणं सहारवक्षस्थलकौस्तुभास्त्रियं नमामि विष्णु शिरसाश्चतुर्भुजम्। ॐ हरेः ॐ नेमाधोमत्पिन्मानः मा जीवः वस्मै यजमानाय धेहि। ईड्यश्च सीवन्यश्च वाज। हरि बोल, हरि बोल, हरि बोल। प्रणवानस्य वेते दधातु एता ओमस्सुभगा विस्मरो पावि प्रक्षोभिस्रायो माणा।